भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डं त्रयोदशः सर्गः। पञ्चवटीगमनं। रामप्रीतोऽस्मि भद्रं ते परितुष्टोऽस्मि लक्ष्मण। अभिवादयितुं यन्मां सम्प्राप्तौ सह सीतया। अध्वश्रमेण वां खेदः बाधते प्रचुरश्रमः। व्यक्तमुत्कण्ठते चापि मैथिली जनकात्मजा। एषा हि सुकुमारी च दुःखैश्च न विमानिता। प्राज्यदोषं वनं प्राप्ता भर्तृस्नेहप्रचोदिता। यथैषा रमते राम इह सीता तथा कुरु। दुष्करं कृतवत्येषां वने त्वामनुगच्छति। एषा हि प्रकृतिस्त्रीणाम् आसृष्टे रघुनन्दन। समस्तमनुरज्यन्ति विषमस्तं त्यजन्ति च। शतह्रतानां लोलत्वं शस्त्राणां तीक्ष्णतां तथा। गरुडानिलयो शैग्र्यम् अनुगच्छन्ति योषितः। इयं तु भवतो भार्या दोषैरेतैर्विवर्जिता। श्लाघ्या च व्यपदेश्या च यथा देवी ह्यरुन्धती। अलङ्कृतोऽयं देशश्च यत्र सौमित्रिणा सह। वैदेह्या चानया राम वक्ष्यसि त्वम् अरिन्दम। एवमुक्तसमुनिना राघवः संयताञ्जलिः। उवाच प्रश्रितं वाक्यं ऋषिं दीप्तमिवानलम्। धन्योऽस्म्यनुगृहीतोऽस्मि यस्य मे मुनिपुङ्गवः। गुणैः स भ्रातृभार्यस्य वरदः परितुष्यति। किं तु व्यादिश मे देशं सोदकं बहुकाननं। यत्राश्रमपदं कृत्वा वसेयं निरतः सुखम्। ततोऽब्रवीन्मुनिश्रेष्ठः श्रुत्वा रामस्य तद्वचः। ध्यात्वा मुहूर्तं धर्मात्मा धीरो धीरतरं वचः। इतो द्वियोजने तात बहुमूलफलोदकः। देशो बहुमृगः श्रीमान् पञ्चवट्यभिविश्रुतः। तत्र गत्वाश्रमपदं कृत्वा सौमित्रिणा सह। रंस्यसे त्वं पितुर्वाक्यं यथोक्तमनुपालयन्। कालोऽयं गतभूयिष्ठः यः कालस्तव राघव। समयो यो नरेन्द्रेण कृतो दशरथेन ते। तीर्णप्रतिज्ञकाकुत्स्थ सुखं राज्ये निवक्ष्यसि। धन्यस्ते जनको राम स राजा रघुनन्दन। यस्त्वया ज्येष्ठपुत्रेण ययातिरिवतारितः। विदितो ह्येष वृत्तान्तः मम सर्वस्तवानघ। तपश्च प्रभावेन स्नेहात् दशरथस्य च। कृतयस्तच्च ते छन्दः विज्ञातस्तपसा मया। इह वासं प्रतिज्ञाय मया सह तपोवने। अधश्च त्वामहं ब्रूमि गच्छ पञ्चवटीमिति। स हि रम्यो वनोद्देशः मैथिली तत्र रंस्यते। स देशश्लाघनीयश्च नातिदूरे च राघव। गोदावर्या समीपे च मैथिली तत्र रंस्यते। प्राज्यमूलफलश्चैव नानाद्विजगणायुतः। विविक्तश्च महाबाहो पुण्यो रम्यस्तथैव च। भवानपि सदारश्च शक्तश्च परिरक्षणे। अपि चात्र वसन् राम तापसान् पालयिष्यसि। एतथा लक्ष्यते वीर मधुकानामहद्वनम्। उत्तरेणास्य गन्तव्यं न्यक्रोधम् अभिगच्छत। ततस्थलमुपारुह्य पर्वतस्याविदूरतः। ख्यातपञ्चवटीत्येव नित्यपुष्पितकाननः। अगस्त्येनैव मुक्तस्तु रामः सौमित्रिणा सह। सत्कृत्या मन्त्रयामास तं ऋषिं सत्यवादिनं।
तौ तु तेनाभ्यनुज्ञातं कृतपादाभिवन्दनं तदाश्रमात् पञ्चवटीं जग्मतुः सह सीतया गृहीतचापौ तु नराधिपात्मजं विषक्ततूणौ समरेष्वकातरं यतोपदिष्टेन पतामहर्षिणा प्रजग्मतुः पञ्चवटीं समाहितौ। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे पञ्चवटीगमनं नाम 13 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।